श्रीसुप्तम् ओ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीं जातवेदो वेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् पूर्वां रथमध्यां हस्तिनाद प्रबोधिनीम् श्रियं देवी गोपं हये श्रीर्मा देवी जुषताम् कासो स्मिताम् हिरण्यप्राकाराम् आद्रां वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामि गोपं हये श्रियं चन्द्रां प्रभासां यशसाजलन्ती श्रियं लोके देवजुष्टाम् ीं शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वामृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्बः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिनासः प्रादुर्भुतो सुराष्ट्रेऽस्मिन् कीर्ति वृद्धिं ददातु मे शुत्वपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाम् कैषिणीम् ईश्वरीं सर्वभूतानां तामि गोपह्वये श्रियं मनसः कामवाकुतिं वाच सत्यमशीमहि शूनां रूपमन्नस्य मयि श्रीश्रेयताम्यशः कर्दमे प्रजाभूता मयि सम्भव श्रियं वासय मेकुले मातरं पद्ममालिनी आपसृजन्तु सिद्धानि चित्रित मे गृहे निज देवीं मातरं श्रियं वासय मेकुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनी मयीं लक्ष्मीं जात वेदो म आवह आद्राङ्गकरिणीं सुवर्णाम् सुवर्णां हेम माहिनीम् सूर्याम्भिरण्मयीं लक्ष्मी जात वेदो म आवह काम आवह जात वेदो लक्ष्मी मनपगामिनी यस्याम् हिरण्यं प्रभुतं गावो दासोश्वान् विन्देयं पुरुषानहम् शुचिः प्रयतो भूत्वा जिहुयादा च वन्वः सूक्तं पञ्चदशर्च श्रीकामः सततं जपे पद्मानने पद्म पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्मक्षी येन सख्यं लभाम्यः अश्वदायै गोदायै धनदायै महा देहि मे पद्मानने पद्मविपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पाद पद्मं मयि सन्निधस्त्वम् पुत्र पौत्रं धनं धान्यं हस्ताश्वादि प्रजानां भवसि माता आयुष्मन् निर्धनम् वायुर्धनम् सूर्योधनम् वसु धनमिन्द्रो बृहस्पतिर्वरुणम् धनमस्तु मे वैलतेय सोमम् पिब सोमम् पिबतु वृतः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनः न क्रोधो न च मात्सर्य न ना लोभो नाशुभामतिः भवन्ति कृतपुण्यानाम् ना श्रीसुक्तम् जपे लये सरोज हस्ते भगवती हरिवल्लभे मनोजे त्रिभुवन भूतिकरी प्रसीद मह्यम् विष्णुपत्नीं क्षमाम् देवी माधवी माधव प्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यचकवल्लभा महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन् श्रीप्रचोदया श्रीवर्चस्वमायुष्यमारोग्यमाविधाचोभवानम् मह्यते धान्यम् धनम् पशुम् बहुपुत्र लाभम् शतसंवत्सरम् दीर्घमायुः ओ